अथ महिषमर्दनी कवचम् अथ वक्षे महेशानी कवचं सर्वकामदम् यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारं पूर्वमुच्चार्य मंत्री मंत्रस्य सिद्धये प्रपठेत कवचं नित्यं मंत्रवर्णस्य सिद्धये विनियोगः। ओम महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः अनुष्टुप् छन्दः आद्यशक्तिः महिषमर्दिनी देवता चतुर्वर्ग फलाप्त्यर्थे विनियोगः। क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी हिकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका विकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वांगे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वांगे पातु मर्दिनी दशाक्षरी महाविद्या सर्वांगे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनांगे यतिरिक्तांगे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानी नशयन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत् सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां
तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिंगे श्मशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम् तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वा तिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमान् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी हिकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं
गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी। न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं शक्रेण च भासितं। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः। अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी। लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा। आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च। अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ। अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ। अमायां वा पूर्णमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यागारे शिवालये। गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः। स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम्। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च। पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान्। आखेटकमुपाख्यानं कूर्मायैव दिनत्रयं। तदाधारेण महारक्षां कवचं सर्वकामदम्। नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित्। वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा। षड्मासैर्वा तिर्भिर्मासैर्विद्वरो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोगी बलवानश्चैव राजाता दासतामियात्। रजस्वला भगे नित्यं जपेत् विद्यां समाहितः। एवं यः कुरुते धीमांस् एवं श्री सदाशिवः। क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। इकारे पातु वदने हिङ्गुलासुरनायिका। सकारे पातु मां श्वेता जिह्वायां च पराजिता। मकारे पातु मां देवी मर्दनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्या हृदये वासपार्श्वे। नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी।
मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत्। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्राः पातु सदा मम। कीर्तिका पातु सततत् अभया सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः। शक्तयः पातु सततं मुद्राः पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्याः पातु सततं सिद्धाः पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदम्। यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं सकरेण च भासितं। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः। अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी। लिखित्वा शुभयोगेन ब्रह्मोन्द्रैर्वैधृतो तथा। आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च। अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ। अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पञ्चमी तिथौ। अमायां वा पूर्णमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यागारे शिवालये। गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः। स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितं। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च। पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान्। आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम्। तदाधारेण महारक्षां कवचं सर्वकामदम्। नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित्। वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा। षड्मासैर्वातिर्भिर्मासैर्विद्वरो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमापनुयात्। आरोगी बलवानश्चैव
राजाता दासतामियात् रजस्वला भगे नित्यं जपेत विद्यां समाहितः एवं यः कुरुते धीमांस् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी इकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका विकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्शवे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुस्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानि नशयन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पञ्चमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा
शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम्। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेदपारगान्। आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम् तदाधारेण महारक्षां कवचं सर्वकामदम्। नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा। षड्मासैर्वातिर्भिर्मासैर्विद्वरो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोगी बलवानश्चैव राजाता दासतामियात्। रजस्वला भगे नित्यं जपेत् विद्यां समाहितः। एवं यः कुरुते धीमान् एवं श्री सदाशिवः। क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। इकारे पातु वदने हिङ्गुलासुरनायिका। सकारे पातु मां श्वेता जिह्वायां च पराजिता। मकारे पातु मां देवी मर्दनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्या हृदये वासपार्श्वे। नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत्। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्राः पातु सदा मम। कीर्तिका पातु सततत् अभया सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः। शक्तयः पातु सततं मुद्राः पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्याः पातु सततं सिद्धाः पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदम्। यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी।
न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सक्रेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत् सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम् तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वा तिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमापनुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमान् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी इकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी
गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत् सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पञ्चमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयं तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वा तिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमापनुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमान् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी
हिकारे पातु वदने हिङ्गुलासुरनायिका। सकारे पातु मां श्वेता जिह्वायां च पराजिता। मकारे पातु मां देवी मर्दनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्या हृदये वासपार्श्वे। नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु। शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत्। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्राः पातु सदा मम। कीर्तिका पातु सततत् अभया सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः। शक्तयः पातु सततं मुद्राः पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्याः पातु सततं सिद्धाः पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी। न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं सक्रेण च भासितं। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः। अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भोजपत्रे महेश्वरी। लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा। आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च। अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ। अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ। अमायां वा पूर्णमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यागारे शिवालये। गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः। स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम्। कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च। पठित्वा पूजयेद् विप्रान्
धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम् तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वातिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमान् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी इकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्
गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिंगे शमशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लेर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम् तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वातिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमापनुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमांस् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी हिकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र
दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लैर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयं तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वा तिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमापनुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमान् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी इकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या
हृदये वास पार्श्वे नाभौ लिंगे गुदे कंठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुस्वजङ्घायुगे तथा सर्वांगे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वांगे पातु मर्दिनी दशाक्षरी महाविद्या सर्वांगे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनांगे यतिरिक्तांगे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रे वैधृतो तथा आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिंगे शमशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लेर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयं तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते
मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वातिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमांस् एवं श्री सदाशिवः क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी इकारे पातु वदने हिङ्गुलासुरनायिका सकारे पातु मां श्वेता जिह्वायां च पराजिता मकारे पातु मां देवी मर्दनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वे नाभौ लिङ्गे गुदे कण्ठे कर्णयो स्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी मर्दिनी पातु सततं मर्दिनी रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्राभयादिषु शमशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यत् दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशानी गगने पातु सर्वदा नन्दिनी पातु सततं मुद्राः पातु सदा मम कीर्तिका पातु सततत् अभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्राः पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्याः पातु सततं सिद्धाः पातु सदा मम सर्वत्र सर्वदा पातु देवी महिषमर्दिनी इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे यतिरिक्ताङ्गे क्रूरे मिथ्यातिभासिणी न स्तवं दर्शयेद् दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं सकरेण च भासितं दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मन्त्राः परमुखा यान्ति शापं दत्त्वा सुदारुणाः अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुङ्कुमेन भूर्जपत्रे महेश्वरी लिखित्वा शुभयोगेन ब्रह्मोन्द्रैर्वैधृतो तथा आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च
अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां षष्ठम्यां वा पंचमी तिथौ अमायां वा पूर्णमायां निशायां प्रान्तरे तथा एकलिंगे शमशाने च शून्यागारे शिवालये गुरुणां वैष्णवेर्वापि स्वयंभू कुसुमैस्तथा शुक्लेर्वा रक्तकुसुमैश्चन्दने रक्तसंयुतैः स्वाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धिः स्वायच्च कर्णेव भासितम् कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद् विप्रान् धनवान् वेद पारगान् आखेटकमुपाख्यानं कूर्मायैव दिनत्रयम् तदाधारेण महारक्षां कवचं सर्वकामदम् नाधयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादिमूको भवेत् दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद् धविष्यासि रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यं प्रजपेत् सदा षड्मासैर्वातिर्भिर्मासैर्विद्वरो भवति ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमापनुयात् आरोगी बलवानश्चैव राजाता दासतामियात् रजस्वला भगे नित्यं जपेत् विद्यां समाहितः एवं यः कुरुते धीमान् एवं श्री सदाशिवः।